अस्तु, श्रूयते खलु? नमो नमः। आं श्रूयते। अस्तु, अद्य सप्तषष्टि प्रसङ्गः। केवलम् अद्य एव अध्ययन एकवारमेव रविवासरः स्वीकुर्मः। चतुर्वादने वयं मिलितवन्तः, परन्तु अग्रिमशनिवासरे पुनः सम्यक् खलु भविष्यति। अद्य नमिता महोदय आगन्तुं न शक्नोति, अतः यदि श्रीमती मालती महोदय अपि न आगच्छति चेत् चित्रस्य वर्णनं कुरु, अनन्तरं वयं मार्जालस्य मुखं द्रष्टुम् आरम्भं कर्तुं शक्नुमः। नो चेत् यदि सीमा महोदय अपि वक्तुम् इच्छति चेत् तस्याः कथा श्रोतुं शक्नुमः। अस्तु, आरम्भं कुर्मः। चित्रस्य वर्णनं कुरु। अग्रिमपुटे एकं चित्रं चिनोतु, तस्य उपरि त्रीणि वाक्यानि रचयतु। दृश्यते वा? आमाम्। अहं वदामि वा? अहं प्रथमचित्रस्य उपरि वदामि। अस्मिन् अस्तु। चित्रे विक्रमबेतालः आम्। चित्रः इति अहं मन्ये। अस्तु। अस्मिन् कथामध्ये बेतालः बहूनि प्रश्नानि एकं कथम् उक्त्वा तदुपरि प्रश्नानि पृच्छति विक्रमस्य प्रति। सः तत् उत्तरं दातव्यम्। एतत् कथा सीरीस् कथाधारावाही समाने सन्ति। तावदेव वा? आम्। अस्तु, अहं नवग्रह उपरि वक्तुमिच्छामि। अत्र नवग्रहाः दृश्यन्ते। तेषां वाहनाः अपि दृश्यन्ते। मध्ये सूर्यभगवान् अस्ति। तस्य परस्परं शनैश्चरः, मङ्गल, शुक्रः, विस्मृतवान्, एकनिमिषं। शुक्रः, मङ्गल, शनैश्चरः, राहु, केतु, चन्द्रः, अन्य किमस्ति? तत् श्लोकः अस्ति खलु। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च हा, गुरु, राहवे अहं केतवे गुरु नमः। विस्मृतवान्। हा, गुरु, तदनन्तरं शुक्रः। हा, शुक्रः अहम् उक्तवान्। अत्र एतत्तु केतु एव। राहु, केतु, मङ्गल, बुधन्। अहं बुधः न उक्तवान्। अतः एव बुधः, अन्य कः अस्ति?
गुरुः शुक्रः शनिः। हा अहम् उक्तवान् अस्तु अन्य किमपि वक्तुं शक्नोमि वा बुधः बृहस्पतेः पुत्रः परन्तु चन्द्रः तारा सोरि बृहस्पतेः भार्या तारा अपहरणं कृत्वा आम्, अ, म्, तयोः मध्ये प्राप्तः पुत्रः बुधः अस्ति अतः किञ्चित् बृहस्पतेः बुधस्य सम्बन्धविषये मैत्र शत्रुता इति न वक्तुं शक्यते परन्तु किञ्चित् क्लेशः भविष्यति यदि जातके बुधः गुरुः द्वौ अपि परस्परं तिष्ठति चेत् तावदेव सीमा महोदय भवती वक्तुं शक्नोति वा अत्र एकः विज्ञापनम् इति दृश्यते आम् पार्ले नाम्ना आम् मिष्टान्नं what do you call chocolate चाक्लेट् candy no that's chocolate it's आम् आम् मिष्टान्नं दिस् इस् candy केण्डी sugar अस्तु candy आम् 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 सत्यं candy शब्दस्य खण्ड candy comes from khanda only the source of candy is khanda eva शर्करा आम्र स्वादस्य आम्ररुच्यः what's the thing सो शुगर् केण्डी केन् बि काल्ड् धौतखण्डी अथवा मधुजा oh is it madhuja धौतखण्डी आम्रसयुक्तः मिष्टान्नकः मधुजा अस्ति सम्यक् अस्ति महोदय मधुजा हम्म, तस्य विज्ञापनमेव दृश्यते एकः बालकः अस्ति तत्र हम्म, किमपि पुरुषः अस्ति वृद्धः इव नास्ति आफ्रिका मूलस्य इव दृश्यते हम्म, तस्य हस्ते भल्लिका भल्लिका राइट स्पियर भल्लिका वा व्हाट्स इट कॉल्ड शल्य शल्य तस्य हस्ते शल्य अपि अस्ति भारतीयमूलतः इति न दृश्यते हम्म, इदं विज्ञापनं बहु 30 वर्षं पूर्वम् आगतम् इति दृश्यते आम् वार्तापत्रे आम् तावदेव धन्योऽस्मि अग्रे गच्छामः निःशब्दो ह्यं सीमा महोदय न सोरि सीमा महोदय न मालती महोदय नास्ति अतः अग्रे गच्छामः सीमा महोदय अधुना वक्तुं शक्नोति वा एकनिमेषः नो चेत् प्रथमं वयं मार्जालस्य मुखम् आरम्भं कृत्वा तदनन्तरं भवत्याः अस्तु तदपि अस्तु कर्तुं शक्नुमः अस्तु खलु आवश्यकम् आम् अवश्यम् अस्तु एकनिमिषम्
दृश्यते वा? आम् दृश्यते। अस्तु। कृपणस्य आम्रम्। अत्र कृपणः अस्ति गङ्गारामः। अस्तु, काव्यमहोदय गङ्गारामः स्वीकरोति वा? आम् अस्तु। ओके। प्रथमं दृश्यं कृपणस्य श्रीनिवासस्य गृहं। श्रीनिवासः प्रविशति। तस्य स्कन्धे स्यूतः अस्ति। कृपणः स्यूततः एकम् आम्रफलं गृहीत्वा पश्यन् स्वगतम्। अहो, अकाले लब्धम् अस्ति इदम् आम्रफलम्। आघ्राय, कथम् अस्ति अस्य सुगन्धः? एकस्य मूल्यम् एकं रूप्यकं। स्यूतात् अन्यत् अपि गृहीत्वा द्वयोः रूप्यकद्वयं। मूल्यं किञ्चित् अधिकमेव, किन्तु अकाले लब्धानि खलु, अतः तावद् मूल्यं भवत्येव। भवतु, गृहे उपविश्य आनन्देन खादामि। विचिन्त्य, किन्तु गृहे सेवकः गङ्गारामः भवति, तस्मै अपि दातव्यं भवति। किं करवाणि? भवतु, फलं कर्तयित्वा तस्मै एकं खण्डं दत्त्वा अन्यत् सर्वमपि अहमेव खादामि। परिक्रम्य, गङ्गाराम, भो गङ्गाराम। प्रविश्य, उपस्थितः श्रीमान्। अपि जानाति मया किम् आनीतम् इति? किम्? पश्यतु, फले दर्शयति। अरे, आम्रफलम्। कथम् अस्मिन् काले प्राप्तम्? बहुमूल्यं दत्त्वा क्रीतं भोः। भवतु, इदानीं खादामि। भवान् एते फले स्वीकरोतु। पाकशालां नीत्वा सम्यक् प्रक्षालयतु। अनन्तरं छुरिकया कर्तयतु। लघून् खण्डान् करोतु। जागरूकः भवतु। एकः अपि खण्डः अधः न पातनीयः। फले ददाति। अस्तु श्रीमान्, तथैव करोमि। स्वीकरोति। कृपणः, शीघ्रम् आनयतु। अद्य आकण्ठं खादामि। स्वगतम्। खादामि इति तन्नाम मह्यं न ददाति इत्यर्थः। सर्वमपि स्वयमेव खादति। प्रकाशम्। अस्तु, इदानीमेव आनयामि। गच्छति। रङ्गमञ्चस्य एकस्मिन् कोणे कृपणः आसन्दे उपविशति। सावधानं पत्रिकां पठति। अन्यस्मिन् कोणे पाकशाला इव अस्ति। तत्र एका उत्पीठिका, तदुपरि एका स्थालिका, चूरिका च सन्ति। गङ्गारामः फलक्षालनस्य अभिनयं करोति। फलं जिघ्रन् स्वगतम्। आहा, कथमस्ति सुगन्धः! कर्तयामि तावत्। कर्तयति। कर्तितं खण्डं नासिकासमीपं नीत्वा, आहा, सुगन्धं जिघ्रामि चेत् इदानीमेव खादामीति भासते। किं करवाणि? अथवा एकं खण्डं खादामि। खादति, रुचिम् अनुभवति च। अहो, अद्भुतं! पुनः एकं खण्डं खादामि। खादित्वा, न अद्भुतं, परमाद्भुतम्। एवमेव खादन् भवति। सीमा महोदय, रविदासः स्वीकरोति वा? I'll speak next. अस्तु, अहं रविदासः स्वीकरोमि। काव्यमहोदय, भवती श्रीनिवासः अपि स्वीकरोतु। प्रविश्य, भो श्रीनिवास महोदय अस्ति वा गृहे? स्वगतम्। हन्त।
एषोऽपि इदानीमेव आगतः खलु? प्रकाशः आम् अस्मि, आगच्छतु। समीपम् आगत्य आम्रगन्धम् आघ्राय अरे कः एषः सुगन्धः आम्रस्य इति भाति। किं भोः आम्रफलम् आनीतवान् किम्? स्वगतम्। अहो, एषः ज्ञातवान् एव खलु, किं करवाणि? भवतु, तस्मै अपि एकं खण्डं दत्वा खादामि। प्रकाशम् आम्, उपविशतु, आम्रफलम् आनीतवान् अस्मि, खादाव। पाकशालादिशि मुखं कृत्वा भोः गङ्गाराम, किं कुर्वन् अस्ति? सर्वमपि खादित्वा अहं गङ्गारां स्वीकरोमि। गङ्गारामः अस्तु सम्भ्रमेण फलानि कर्तयन् अस्मि। शीघ्रम् आनय, खादामि। स्वगतम्। अहो मया फलद्वयमपि समापितमेव खलु भगवन् किं करवाणि इदानीम् उच्चैः आनयामि किन्तु किं भोः? उपायं चिन्तयित्वा आम्रबीजादिकं निगूहति। एषः बहु विलम्बं करोति, अहमेव गत्वा विचारयामि। पाकशालां गत्वा किं भोः, का समस्या भवतः? छुरिकां दर्शयन् स्वामिन् एषा छुरिका तीक्ष्णा नास्ति अतः कर्तयितुम् एव न शक्यते। तावदेव वा? प्रथमम् उद्घर्षणेन एतां तीक्ष्णीकरोतु, अनन्तरं कर्तयतु। श्रीमन् तदहं न जानामि। तावदपि न जानाति? भवतु, अहमेव करोमि। भवान् बहिः गत्वा स्वच्छतां करोतु। अस्तु तथैव करोमि। धावनिव बहिः आगच्छति श्रीनिवासः उद्घर्षणशिलायां छुरिकां सम्यक् तीक्ष्णीकुर्वन् भवति। स्वागतम्। इदानीं किं करोमि? विचिन्त्य एवं करोमि। रविदासस्य समीपम् आगत्य भो महाशय, कुशलं वा? आम्। भवान् आम्रफलं खादामि इति सन्तोषेण उपविष्टवान् खलु? तेनोक्तं किल अतः। हन्त, भवान् अस्ति अतीव सज्जनः। भवतः विषये करुणा जायते मम मनसि। करुणा इति किमर्थम्? स्वामिनः रहस्यं सेवकेन मया न वक्तव्यं, किन्तु भवान् इति कृत्वा वदामि। किं तत् वदतु। मम स्वामिनः एषु दिनेषु कश्चन रोगः आरब्धः अस्ति। कः सः रोगः? भवान् न विश्वस्यात्, सः कश्चन भयङ्करः मनोरोगः। तेन सह किं करोति? यः गृहम् आगच्छति तं भवेत् आम्रफलं ददामि इति मृदुवचनेन विश्वास्यान् अन्ते। अन्ते किं करोति भोः? भाययन् इत्युक्ते I think you have to create fear in me. पाठयति ओ पठति पाठयति खलु भीत्या भाययन्। अस्तु। आगतस्य कर्णौ कचक् इति कर्तयति। उत्थाय सत्यं वा विश्वसितुमेव न शक्यते किल। यदि संशयः अस्ति तत्र पश्यतु, सज्जतां कुर्वन् अस्ति। तं पदद्वयम् अग्रे नीत्वा दर्शयति। श्रीनिवासः साभिनयं छुरिकां तीक्ष्णीकुर्वन् तस्याः धारां परिशीलयन् च भवति। तद् दृष्ट्वा रविदासः भयेन
कम्पते। दृष्टं खलु अधुना विश्वासः आगतः वा? सत्यं भोः, भवता उपकारः कृतः। मम आम्रफलम् अपि मास्तु, किमपि मास्तु, इदानीमेव धावामि। धावति। तस्य धावनानन्तरम् आनन्देन जीवितः अहम्। श्रीनिवासः पाकशालातः आगत्य, भोः इदानीं पश्यतु, छुरिका कथं तीक्ष्णा जाता इति। इदानीं फलं कर्तयाम। पुरतः दृष्ट्वा, अरे एषः कुत्र गतवान्? किं वदामि श्रीमान्, सः किम् अभवत्? वदतु भोः। सः फलद्वयमपि चोरयित्वा धावितवान् एव। सत्यं वा? द्वारसमीपं धावन्, भोः एकं वा ददातु। अन्तः गच्छति। पृष्ठतः गङ्गारामः अपि धावति। रविदासः प्रविश्य हस्तद्वयेन कर्णौ पिधाय धावन्, एकमपि न ददामि। तस्य पृष्ठतः श्रीनिवासः धावति। कथमस्ति मम उपायः? दुष्ट सहायकः अस्ति। सम्यक् आसीत्। रक्षाबन्धनोत्सवः पठावः वा? आमस्तु। शिक्षिका सर्वे। भवती शिक्षिका स्वीकरोतु महोदय। विद्यालयः शिक्षिका स्थिता अस्ति। गङ्गा, शरावती, सन्दीपः, अन्ये त्रयः बालाश्च प्रविशन्ति। शिक्षिका, गङ्गे, शरावती, सन्दीप, सर्वे आगताः वा? आम्, आगताः, सर्वे आगताः। इदानीं भवन्तः किम् अस्ति तत्? पङ्क्तिद्वये उपविशन्तु, अस्तु वा? अस्तु। इदानीम् एकैकः अपि एतत् एकं गृह्णातु। रक्षासूत्रं ददाति, छात्राः गृह्णन्ति। गङ्गा सूत्रं दर्शयन्ति। आर्ये किम् एतत्? एतदस्ति रक्षासूत्रं। शरावती, एतत् गृहीत्वा किं करणीयम् आर्ये? वदामि, वयं सर्वे अद्य रक्षाबन्धन उत्सवस्य आचरणं कुर्मः। तदर्थमेव रक्षासूत्राणि दत्तवती। सर्वे परस्परम् अभिमुखं तिष्ठन्तु। स्थितवन्तः वा? आम्, स्थितवन्तः। इदानीम् एकः अन्यस्य दक्षिणहस्ते रक्षासूत्रं बध्नातु, अन्यः एतस्य हस्ते बध्नातु। शरावती, आर्ये किमर्थम् एतत् रक्षाबन्धनं कुर्मः? एतत् रक्षासूत्रं परस्परसौहार्दस्य, प्रेमभावनायाश्च प्रतीकम् अस्ति। श्रावणपूर्णिमादिने वयं सर्वे रक्षाबन्धनं कृत्वा उत्सवस्य आचरणं कुर्मः। ज्ञातं वा? आम्, ज्ञातम्। सर्वे बन्धनं कृतवन्तः वा? आम्, कृतवन्तः। दृष्ट्वा, अहो, तत्र कापि आगच्छन्ती अस्ति, का सा? शरावत्याः माता शोभा प्रविश्यति। शरावती, ओ मम माता आगतवती। एवं वा, समीचीनम्, आगच्छतु भगिनी, उपविशतु। शोभा, धन्यवादः। कः विशेषः? कथमद्य भवती अकस्मात् विद्यालयम् आगतवती? अद्य विद्यालये कश्चन उत्सवः अस्ति इति मम पुत्री उक्तवती।
कः उत्सवः कथम् आचरन्ति इति पश्यामि इति आगतवती। भवती जानाति एव, श्रावणपूर्णिमदिने रक्षाबन्धनं कुर्वन्ति किल, तम् उत्सवं वयं विद्यालयेऽपि आचरामः इति चिन्तितवन्तः, अतः एव बालान् शीघ्रमेव आगच्छन्तु इति सूचितवती। किन्तु भगिनी, रक्षाबन्धनं सर्वे कर्तुम् अर्हन्ति किम्? किमर्थं संशयः? मया श्रुतं यत् भगिन्यः भ्रातॄणां हस्तेषु रक्षासूत्राणि बध्नन्ति इति। तत्तु सत्यमेव, पूर्वं तथैव रूढिः आसीत्। भगिनी रक्षाबन्धनं करोति, मम रक्षणस्य उत्तरदायित्वं भवदीयम् इति भ्रातरं सूचयति। आम्, अहमपि तथैव श्रुतवती आसम्। अनन्तरं गच्छता कालेन सर्वे अपि रक्षाबन्धनम् आरब्धवन्तः। तर्हि सर्वे अपि रक्षाबन्धनं कर्तुम् अर्हन्ति वा? अवश्यम् अर्हन्ति। वयं रक्षासूत्रं भ्रातृभावस्य प्रतीकं चिन्तयामः। एतस्य धारणेन वयं सर्वे सहोदराः इति भावना अस्मासु जागरिता भवति। भगिनी, अद्य भवत्याः सकाशात् बहवः विषयाः ज्ञाताः। धन्यवादः। स्वागतम्। इदानीं बालाः सर्वे अपि रक्षाबन्धनं कृतवन्तः खलु? तर्हि उत्सवः समाप्तः वा? न, इतोपि अस्ति। इदानीं मधुरवितरणम् अस्ति। गङ्गे, शोभा भगिन्यै मधुरं ददाति वा? अस्तु आर्यै, शोभायै यच्छन्ति, कृपया स्वीकरोतु। धन्यवादः। शिक्षिका, भवन्तः सर्वे अपि स्वीकुर्वन्तु। गङ्गे, सर्वेभ्यः ददातु। गङ्गा ददाति, सर्वे स्वीकृत्य धन्यवादः इति वदन्ति। गङ्गा, शिक्षिकायै यच्छन्ति। आर्ये, भवती अपि स्वीकरोतु। शिक्षिका, अस्तु स्वीकरोमि, धन्यवादः। सर्वे मधुरं खादित्वा गच्छन्ति। प्रायशः अन्तिम अस्तु, तावदेव। अस्तु, सीमा महोदय, अधुना वक्तुं शक्नोति वा? सीमा महोदय? अवश्यं वदामि। अस्तु। एकनिमेषः। कुत्र अस्ति? आरम्भं करोमि वा? आम्। अस्तु, नमः सर्वेभ्यः। अद्य अहं स्वस्य पर्वतारोहणानुभवं कतिपयान् वक्तुम् इच्छामि। गतसप्ताहे मम हिमालयन् पर्वतारोहणविषये उक्तवती। अद्य ये कर्णाटकराज्ये कृतवती तस्य विषये वदामि। 6 यात्राः कृतवती। तासु 5 कर्णाटकस्य पश्चिमघट्टप्रदेशे आसन्। वेस्टर्न् घाट्स् पश्चिमघट्टप्रदेशे आसन्। प्रथमा कुद्रेमुखः आसीत्। तस्य उन्नतिः 6014 फीट् पादमिति आसीत्। वर्षा ऋतुः अभूत् इति हरितिमा पूर्णमासीत्। द्वितीया बण्डाजे अर्बी इति आसीत्। सा जलपातः यः पर्वतशिखरात् दृश्यते। उन्नतिः 200 फीट् पादमिति आसीत्। तृतीयं पर्वतारोहणम् उत्तरी बेट्टा इति आसीत्, किन्तु स लघुः पर्वतः अधिकतया गिरिशिखरसदृशः आसीत्। सा पिक्निक् आसीत् इति सरलं च आसीत्। चतुर्थं पर्वतारोहणं तडियाण्डन्मोळ् वर्षायात्रायाम् आसीत्। सः उत्तमः अनुभवः आसीत्।
उन्नतिः 5,735 पादमिति आसीत् 5,735 फीट् पञ्चमं पर्वतारोहणं नन्दिगिरेः समीपे स्कन्दगिरौ आसीत् षष्ठीयात्रा वर्षाकाले आगुम्बे इति गमनम् आसीत् अहं बहुभिः रक्तशोषक जनुकाभिः दष्टः लीचस् ब्लड् सकिङ्ग् कजलुकाभिः संस्कृते किं महोदय? कजलुक लीच् वा? हा एका मम मुखे अपि अलब्धवती ओ एतानि प्राणिनः कथं मम पादौ साक्स् अपि साक्सेभ्यः अपि प्रविष्टवन्तः इति अहं चिन्तयामि इदानीं किं कुत्र अस्ति भावचित्रं दर्शयामि ओ अस्तु प्रदर्शयतु महोदय। एकनिमिषः दृश्यते इति मन्ये आम् इदम् आगुम्बे ओ अत्र एव मम साम्संग् मोबैल् फोन् नाशम् अभवत् नष्टम् अभवत् पाकेट् मध्ये स्थापितवती तर्हि विस्मृतवती महोदय अत्र छायाचित्रे ये सन्ति ते अन्ययात्रिकायाः वा अथवा भवत्याः मित्राणि वा? न अन्ययात्रिकः ओ गणे ये अस्ति ओ अत्र भवती कुत्र अस्ति? रक्तवर्णे अस्ति जाकेट् खलु ओ अस्तु अस्तु। मम वयः केवलं 48 अतः तदा सर्वे अपि 20 24 26 वयम् अस्ति इदमस्ति ताडियन्दन्बोल् मान्सून् ट्रेक् भावचित्रे ये महिला अस्ति सा मम सूपर् जूनियर् फ्रम् MBA ओ by chance I met her कुद्रेमुख इदमस्ति उत्तरी बेट्ट बहु सरलमस्ति बन्दाजी अर्वे जलपातः बन्दाजी अर्बी मार्गे मध्ये कुत्रापि रानीझरी पॉइंट अस्ति तत् स्थानतः वेस्टर्न् घाट्स् बहुतः दृश्यते तर्हि अन्यमपि अस्ति दृश्यते दृश्यते पाटलवर्ण वस्त्राणि अहं चेञ्ज् कृतवती पुनः शेर् करोमि तद् न दृश्यते पुनः शेर् करोमि कुत्र अस्ति विण्डो इदानीं एतत् स्कन्दगिरि वा? आमां भवान् तत्र गतवान् वा? आम् तत्र गत्वा अहं किं सूत्रमपि स्वीकृतवान् हस्ते परन्तु तदनन्तरं CAT परीक्षा अहं
दातुं गतवान् तत्र ते कर्तनं कृतवन्तः अहं बहु वाट् टु से अप्सेट् अभवान् तदनन्तरम् अहं पुनः निराशः भूत्वा पुनः CAT परीक्षा न ददामि इति अहं That word was nivritti. नृवृत्ति कृतवान् सङ्कल्पः कृतवान् पुनः CAT परीक्षा न ददामि इति तथैव एव कृतवान् पुनः न दत्तवान् इदमस्ति तत्र प्राचीनकालतः मन्दिरं देवालयं परन्तु तस्य उपरि सर्वे गच्छन्ति खलु न तत्तु अन्यत् अस्ति ओ तावदेव अस्तु धन्योऽस्मि महोदय अत्रैव स्थापयामः अग्रिमशनिवासरे पुनर्मिलामः धन्यवादः सर्वेभ्यः कृते राम राम मिलामः राम राम